इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः अयं संजय दत्तसति। आदौ मुख्याः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः ऐतिहासिकं रकाबगंज इत्याख्यं सिक्ख ईशोपासनागृहं प्राप्य गुरवे तेग बहादुर वर्याय श्रद्धासुमनांसि समार्पयत्। द्विदिवसीय पश्चिमबंगाल यात्रारतः केन्द्रीयो गृहमन्त्री शान्तिनिकेतनस्थ विश्वभारती विश्वविद्यालय यात्रां समपादयत्। गुरवे रवीन्द्रनाथ ठाकुराय सश्रद्धं पुष्पाञ्जलिः समर्पितस्तेन। कोविड-19 इति वैश्विक संक्रमणं विरुध्य भारतीय प्रयासः फलान्वितो जायते। देशे कोविड-19 संक्रमण प्रत्यवाप्तिमितिः विवर्ध्य 5.1% यावत् अंकिता। स्वस्थ भारतम् इत्यभियानान्तर्गतं साइक्लोथॉन इत्याख्यायै द्विचक्रिका धावन स्पर्धायै प्रायः 12.5 संख्याकाः प्रतिक्रिया प्रविष्टयः समधिगताः। अपि च अन्ताराष्ट्रिये वार्ते। नेपालदेशीयेन प्रधानमन्त्रिणा केपी शर्मा ओली वर्येण मन्त्रिपरिषदः उपवेशनं समाहूय संसदः प्रतिनिधिसभायाः निरसनाय अनुशंसापरः निर्णयो अभिस्वीकृतः। पश्चिमोत्तर दिग्भागीये अफगानिस्तानदेशे अद्य एकस्मिन् कारयाने दुरापादिते बम विस्फोटकारणेन 8 जनाः उपरताः, 15 जनाश्च व्रणिताः सूच्यन्ते इति। प्रिय श्रोतारः, कोविड-19 इति वैश्विक संक्रमणं विरुध्य राष्ट्रम् ऐक्यभावनया युध्यते। भवन्तोऽपि संक्रमणम् इदं परास्तुं सन्नद्धाः भवन्तु। मुखनासिकाच्छादकं, सामाजिकदौर्यानुपालनं, पाणिपाद प्रक्षालनं च इति उपायत्रयं सर्वदैव अवधारयन्तु इति। यतोहि कोरोना प्रतिरोधि नियमपालनमेव कुशाग्रबुद्धिपरिचायकम्। अधुना वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः सिक्ख मतावलम्बिनां रकाबगंज इत्याख्यम् ईशोपासनागृहं सम्प्राप्य गुरवे तेग बहादुर वर्याय श्रद्धाञ्जलिं समार्पयत्। गुरुः तेग बहादुर वर्यः महत्कार्याय सर्वोच्च बलिदानाय अभिज्ञायते। प्रधानमन्त्री नरेन्द्र मोदी ट्वीट इति सामाजिकालेखे समसूचयत् यदसौ अद्य प्रातः ऐतिहासिके रकाबगंज साहिब इत्याख्ये स्थले प्रार्थनाः अकरोत्, यत्र गुरुतेग बहादुर वर्यस्य अन्तिम संस्कारो विहितः आसीत्। प्रधानमन्त्रिणा साष्टांग प्रणामः उपस्थापितः। एवञ्च श्रीमोदिनं समेत्य लक्षशः जनाः गुरोः तेग बहादुर शिक्षायाः प्रेरणाम् अप्राप्नुवन् इति। प्रधानमन्त्री श्रीमोदी हर्षं प्राकटयन् प्रावोचत् यत् अयं हि गुरोः आशीर्वादरूपं यत् गुरोः 400 प्रकाशपर्वणः विशेषावसरः राष्ट्रिय जनतान्त्रिक संयुति प्रशासनकाले समायोक्ष्यते। अवसरेऽस्मिन् प्रधानमन्त्रिणा गुरोः तेग बहादुर वर्यस्य प्रकाशपर्व इदम् ऐतिहासिकरूपेण आमानयितुं जीवने तदीयाः शिक्षाः स्वीकर्तुं जनाः प्रार्थिताः। प्रधानमन्त्रिणो न कापि पूर्वयोजनया सुरक्षाचक्राधृते च गुरुद्वारा इति ईशोपासनागृहं गमनेन न खलु जनाः कीदृशमपि असुविधाम् अनुभूतवन्तः। अवधेयास्पदं तथ्यमिदं यत् ह्यः हुतिंगत दिवसावसरे प्रधानमन्त्रिणा गुरवे तेग बहादुर वर्याय श्रद्धासुमनांसि अर्पितानि आसन्। अपि च न्यायपूर्ण समावेशी समाजाय तदीयाः साहसिक दृष्टिकोणः स्मारितः आसीत्। ध्यानास्पदं तथ्यमिदं यत् गुरुः तेग बहादुरः 21+1600 वर्षे जनिं लेभे। अपि च अस्यैव शताब्दस्य 75तमे वर्षे जनकल्याणाय स्वीय सर्वोच्च बलिदानं प्राददात्। अवधेयं तथ्यमिदं यत् मुगल आततायिभ्यः पीड्यमानानां काश्मीरीय पंडितानाम् अधिकाराय कर व्यवस्थापाकरणाय च अनेन अनुरोधः कृतः आसीत्। हन्त मुगल शासनादेशस्य अवज्ञायै अस्य शिरच्छेदनं कृतम् आसीत्।
द्विदिवसीय व्यापिन्यां स्वीय पश्चिमबंगाल यात्रायां केन्द्रीयो गृहमन्त्री श्री अमितशाहः गुरवे रवीन्द्रनाथ ठाकुर वर्याय श्रद्धाञ्जलिम् अभ्यर्पयत्। अनन्तरम् असौ विश्वभारती विश्वविद्यालयस्य संगीत भवने तदीय गीताधारितं नृत्यम् अपश्यत्। श्री अमितशाहः अब्रवीत् यत् महात्मगान्धिः सुभाषचन्द्रबोसश्च गुरोः रवीन्द्रनाथ टैगोर वर्यात् प्रेरणां प्राप्तवन्तौ। ध्यातव्यमस्ति यत् अद्य गृहमन्त्रिणो अमितशाहस्य द्विदिवसीय यात्रायाः द्वितीयम् अन्तिमं च दिवसम् अस्ति। असौ विश्वभारत्याः केन्द्रीय कार्यालयस्य पुरतः विवेकानन्द सरानी इत्याख्यं मार्गम् अपि समुद्घाटयत्। अस्यां यात्रायां गृहमन्त्रिणः बोलपुरे हनुमान मन्दिरतः बोलपुर सर्किल पर्यन्तं मार्गप्रदर्शन कार्यक्रमोऽपि वर्तते। ह्यः स्वीय बंगाल यात्रायाः प्रथमे दिवसे गृहमन्त्री एकस्यां जनसभायां ममता प्रशासनं कटवालोचयत्। प्रावोचत् यत् आगामि विधानसभा निर्वाचने भाजपादलं 200 विधानसभासनानि जेष्यति इति। कोविड-19 इति वैश्विक संक्रमण दिशा भारतं सुदृढां स्थितिं भजते। भारते अनारतं प्रत्यवाप्तिमितौ परिष्कारः समभिवर्ध्य प्रतिशतं 5.1 मितः जाजायत। विगते अहोरात्रे 29,000 जनाः स्वस्थीभूताः। स्वास्थ्य मन्त्रालयेन उक्तं यत् आहत्य 80,095 जनाः स्वस्थीभूताः इति। प्रिय श्रोतारः, इदं संस्कृतवार्ता प्रसारणम् आकाशवाणीतः प्रसार्यते। दैशिकीः वैदेशिकीश्च प्रत्यग्रवार्ताः ज्ञातुं नुदन्तु न्यूज ऑन AIR इति अस्माकम् अन्तर्जालीय वेबफलकम्। नेपालदेशीयः प्रधानमन्त्री पदासीनः KP शर्मा ओली वर्यः अद्य प्रातः मन्त्रिपरिषदः उपवेशनं समाकारयत्। मन्त्रिपरिषद उपवेशने असौ संसदः प्रतिनिधिसभायाः निरसनाय अनुशंसयत्। प्रधानमन्त्रिणः KP शर्मा ओली इत्यस्य आध्यक्ष्ये समनुष्ठिते अस्मिन् उपवेशने राष्ट्रपतिद्वारा संसदः प्रतिनिधिसभायाः निरसनाय अनुशंसा निर्णयो विहितः। अस्य शताब्दस्य 17 वर्षे चितायां संसदः प्रतिनिधिसभायां 75,200 सदस्याः सन्ति। प्रधानमन्त्री ओली मन्त्रिपरिषदः निर्णयानन्तरं राष्ट्रपतिभवनम् अधिप्राप्तः इति सूच्यते। प्रतिवेशी अफगानिस्तानदेशे अद्य एकस्मिन् कारयाने विस्फोटकारणेन 8 जनाः मृत्युम् उपगताः। अपरतः 15 जनाः व्रणिताः सूच्यन्ते। अधिकारिभिः संसूचितं यत् राजधान्याः पश्चिम दिग्भागे कारयाने आतंकवादिभिः इदं कुकृत्यं दुरापादितम्। तद्देशीय आन्तरिक विभागेन प्रवक्त्रा प्रोक्तम् आतंकवादिभिः दुरापादिते अस्मिन् आक्रमणे मृतकेषु महिलाः शिशवश्च अन्यतमाः वर्तन्ते इति। उत्तरप्रदेश प्रशासनेन ग्रामीण क्षेत्रेषु सम्पत्ति भू सम्बद्ध विवाद निवारणाय वरासत इति नाम्ना विशेषाभियानं प्रवर्तितम्। ग्रामीण क्षेत्रेषु भू सम्बद्ध समस्यायाः समापयितुम् एतदभियानं प्राथम्येन प्रचाल्यते। भूमि सम्पत्ति सम्बद्ध समस्यासु ग्रामीण जनानां शोषणोन्मूलनम् अस्य अभियानस्य उद्देश्यम् अन्यतमं वर्तते। एतदभियानम् आगामि वर्षे फरवरी मासस्य 15 दिनाङ्कं यावत् प्रवर्तयिष्यते इति। प्रधानमन्त्रिणा नरेन्द्रमोदिना दृश्य श्रव्य परान्तर्जालीय माध्यमेन वियतनाम देशीयेन समकक्षीयेन गुयेन जुआन फुक वर्येण साकं शिखर सम्मेलनं समनुष्ठास्यति इति। सम्मेलनावसरे उभाभ्यां नेतृभ्यां द्विपक्षीय क्षेत्रीय वैश्विक विषयेषु च अस्य विचाराः प्रकटयिष्यन्ते इति। दिसम्बर मासस्य 7 दिनाङ्के स्वस्थ भारतम् इत्यभियानस्य द्विचक्रिका स्पर्धायाः समारब्धे द्वितीये संस्करणे देशस्य सर्वविध क्षेत्रेभ्यः बृहन्मात्रायां प्रविष्टि प्रतिक्रियाः समधिगताः। अवधेयं यत् अचिरमेव खेलमन्त्रिणा किरण रिजिजू वर्येण सामाजिक सञ्चार माध्यमेन अभियानमिदं समारब्धमासीत्। अभियाने द्विचक्रिका चालकाः सहभागितां वहन्ति, अपि च देशस्य कीर्तिलब्ध जनानां समर्थनम् अपि प्राप्यते इति।
वार्ताः।